अधिकार। वयं भारतस्य जनाः, भारतं सम्पूर्णस्य उच्चसम्पन्नं समाजवादिनं सम्प्रदायनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं, तस्य समस्तं नागरिकान् च सामाजिकम् आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्ते आस्थाया धर्मस्य उपासनाया च स्वतन्त्रतां प्रतिष्ठाया अवसरस्य च समतां प्रापयितुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च सुनिश्चयितां बन्धुतां वर्धयितुं कृतदृढसङ्कल्पाः अस्याम् अस्मदीयायां संविधानसभायाम् अद्य दृष्टिय नवचत्वारिंशत् अधिकं नवदशशतं तमे वर्षे नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के षडधिकं द्विसहस्रतमे विक्रमसंवत्सरे मार्गशीर्षे शुक्लपक्षे सप्तम्यां तिथौ एतेन इदं संविधानम् अङ्गीकृतम् अधिनियमितम्